ಶ್ರೀ ಗಣಪತಿ ಶಾರದಾ ಗುರುಭ್ಯೋ ನಮಃ ಶ್ರೋತೃಗಳಿಗೆ ಅವಧೂತ ಗೀತೆಯ ಮೂರನೇ ಅಧ್ಯಾಯದ ಶ್ಲೋಕ ಗಾಯನಕ್ಕೆ ಸ್ವಾಗತ ಗುಣವಿಗುಣ ವಿಭಾಗೋ ವರ್ತತೆ ನೈವಿತ್ ರಹೀನ ನಿರ್ಮಲಂ ನಿಷ್ಪ್ರಪಂಚಂ गुणविगुणविहीनं व्यापकं वैश्वरूपं कथमहमिह वन्दे व्योमरूपं शिवं वै श्वेतादिवर्णरहितो नियतं शिवश्च कार्यं हि कारणमिदं हि परं शिवश्च एवं विकल्परहितोहमलं शिवश्च स्वात्मानमात्मनि सुमित्र कथं नमामि निर्मूलमूलरहितो हि सदोदितोऽहं निर्धूमधूमरहितो हि सदोदितोऽहम् निदीपदीपरहितो सदो हि सदोदितोऽहं ज्ञानामृतं समरसं गगनोपमोऽहम् निष्कामकाममिह नाम कथं वदामि निःसङ्गसङ्गमिह नाम कथं वदामि निःसारसाररहितं च कथं वदामि ज्ञानामृतं समरसंगनोपमोऽहम् अद्वैतरूपमखिलं हि कथं वदामि द्वैतस्वरूपमखिलं हि कथं वदामि नित्यं त्वनित्य सत्यमखिलं हि कथं वदामि ज्ञानामृतं समरसं गगनोपमोऽहम् स्थूलं हि नो नहि कृशं न गतागतं हि आद्यन्तमध्यरहितं न परापरं हि सत्यं वदामि खलु वै परमार्थतत्त्वम् नानामृतं समरसं गगनोपमोऽहम् संविद्धि सर्वकरणानि न भोनिभानि संविद्धि सर्वविषयांश्च न भोनिभांश्च संविद्धि चैकममलं न हि बन्धमुक्तम् समरसं समरसङ्गगनोपमोहम् दुर्बोधबोधगहनो न भवामि तात दुर्लक्ष्यलक्ष्यगहनो न भवामि तत आसन्नरूपगहनो न भवामि तात मृतं समरसं गगनोपमोहम् निष्कर्मकर्म दहनो ज्वलनो भवामि दहनो ज्वलनो भवामि निर्देहदेहदहनो ज्वलनो भवामि ज्ञानामृतं समरसं गगनोऽपमोऽहम् निष्पापपापदहनो हि हुताशनोऽहम् निर्धर्मधर्मदहनो हि हुताशनोऽहम् निर्बन्धबन्धदहनो हि हुताशनोऽहम् नानामृतम् समरसङ्गदनोपमोऽहम् निर्भावरहितो न भवामि वत्स निर्योगयोगरहितो न भवामि वत्स निश्चितचित्तरहितो न भवामि वत्स नानामृतं समरसं गदनोपमोऽहम् निर्मोहमोहपदवीति न मे विकल्पो निःशोकशोकपदवीति न मे विकल्पः निर्लोभलोभपदवीति भा न मे विकल्पो ज्ञानामृतं समरसं गगनोपमोहम् संसारसन्तति लता न च मे कदाचित् सन्तोषसन्ततिसुखो न च मे कदाचित् अज्ञानबन्धनमिदं न च मे कदाचित् ज्ञानामृतं समरसं गगनोपमोहम् संसारसन्ततिरजो न च मे विकारः सन्तापसन्ततितमो न च मे विकारः स त्वम् स्वधर्मजनकम् न च मे विकारो नानामृतम् समरसङ्गदनोपमोहम् सन्तापदुःखजनको न विधिः कदाचित् सन्तापयोगजनितं न मनःकदाचित् यस्मादहं न च मेकदाचित् ज्ञानामृतं समरसं गगनोपमोहं। निष्कम्पकम्पनिधनं न विकल्पकल्पं स्वप्नप्रबोधनिधनं न हिताहितं हि निःसारसारनिधनं न च राचरं हि ज्ञानामृतं समरसं गगनोपमोहम् नो वेद्यवेदकमिदं न च वाचामगोचरमिदं न मनो न बुद्धिः एवम् कथम् हि भवतः कथयामि तत्त्वं ज्ञानामृतं समरसं गगनोपमोहम् निर्भिन्नभिन्नरहितं परमार्थतत्त्वम् अन्तर्बहिर्न हि कथं परमार्थतत्वं। म्भवं न च रतं नहि वस्तु किञ्चित् ज्ञानामृतं समरसं गगनोपमोहम् रागादिदोषरहितं त्वहमेव तत्त्वं दैवादिदोषरहितं त्वहमेव तत्त्वं संसारशोकरहितं हमेव तत्त्वं नानामृतं समरसं गगनोपमोऽहम् स्थानत्रयं यदि च नेति कथं तुरीयं कालत्रयं यदि च नेति कथं दिशश्च शान्तं पदं हि परमं परमार्थतत्त्वम् ज्ञानामृतं समरसं गगनोपमोहम् दीर्घो लघुः पुनरितिह न मे विभागो विस्तारसङ्कटमितिह न मे विभागः कोणं हि वर्तुलमितिह न मे विभागो नानामृतं समरसं गगनोपमोऽहम् माता पितादितनयादि न मे कदाचित् जातमृतं न च मनो न च मे कदाचित् स्थिरमिदं परमार्थतत्त्वं ज्ञानामृतं समरसं समरसङ्गगनोपमोहम् शुद्धं विशुद्धमविचारमनन्तरूपम् निर्लेपलेपमविचारमनन्तरूपम् निष्खण्डखण्डमविचारमनन्तरूपम् ज्ञानामृतं समरसंवदनोपमोहम् ब्रह्मादयः सुरगणाः कथमत्र सन्ति स्वर्गदयो वसतय कथमत्र सन्ति यद्येकरूपमममलम् परमाथतत्त्वम् ज्ञानामृतं समरसं गगनोपमोहं। निर्नेति नेति विमलो हि कथं वदामि निःशेषशेषविमलो हि कथं वदामि निर्लिप्तलिप्तविमलो हि कथं वदामि ज्ञानामृतं समरसंगदनोपमोऽहम् निष्कर्म कर्म परमं सततं करोमि निस्सङ्गसङ्गरहितं सततं विनोदं निर्देहदेहरहितं सततं विनोदम् ज्ञानामृतं समरसङ्गगनोपमोहम् मायाप्रपञ्चरचन न च मे विकारो कौटिल्यदम्भरचना न च मे विकारः सत्यानृतेति रचना न च मे विकारो नानामृतं समरसंगनोपमोहम् सन्ध्यादिकालरहितं न च मे ह्यन्तप्रबोधरहितं बधिरो नहितं न च भावशुद्धानामृतं समरसं गगनोपमोहम् निर्नाथनाथरहितं हि निराकुलं वै निश्चित्तचित्तविगतम् हि निराकुलं वै संविद्धि सर्वविगतं हि निराकुलं वै नानामृतं समरसं गगनोपमोऽहम् कान्तारमन्दिरमिदं हि कथं वदामि संसिद्धि संशयमिदं हि कथं वदामि निरन्तरसमं हि निराकुलं वै नानामृतं समरसं गदनोपमोऽहम् निर्जीवजीवरहितं सततं विभाति निर्बीजबीजरहितं सततं विभाति निर्वाणबन्धरहितं सततं विभाति ज्ञानामृतं समरसं गगनोपमोहम् सम्भूतिवर्जितमिदं सततं विभाति संसारवर्जितमिदं सततं विभाति संहारवर्जितमिदं सततं विभाति नानामृतं समरसं गगनोपमोहम् उल्लेखमात्रमपि मा तेन च नामरूपम् निर्भिन्नभिन्नमपि तेन ना हि वस्तु किञ्चित् निर्लज्जमानसकरोषि कथम् विषादम् ज्ञानामृतं समरसम् गगनोपमोहम् किम् नाम रोदिशि सखेन जरा न मृत्युः किं नाम रोदिषि सखेन च जन्मदुःखम् किं नाम रोदिषि सखेन च ते विकारो ज्ञानामृतं समरसं गगनोपमोऽहम् किं नाम रोदिषि सखेन च ते स्वरूपम् किं नाम रोदिषि सखे नचते विरूपम् किं नाम रोदिषि सखे नचते वयांसि नानामृतं समरसं गगनोपमोहम् किं नाम रोदिषि सखे नचते वयांसि किं नाम रोदिषि सखे न चते मनांसि किं नाम रोदिषि सखेन तवेन्द्रियाणि ज्ञानामृतं समरसं गगनोपमोहम् किं नाम रोदिषि सखे न चतेऽस्ति कामः किं नाम रोदिषि सखे न चते प्रलोभः किं नाम रोदिषि सखे न चते विमोहो ज्ञानामृतं समरसं गगनोपमोहम् ऐश्वर्यमिच्छसि कथं न धनानि ऐश्वर्यमिच्छसि कथं नचते हि पत्नी ऐश्वर्यमिच्छसि कथं नचते ममेति नानामृतं समरसं गगनोपमोहम् लिङ्गप्रपञ्चदनुषि नचते न मे च च विभाति भिन्नम् निभेदभेदरहितं न च तेन मे च ज्ञानामृतं समरसं गगनोपमोहम् नो वाणुमात्रमपि ते हि विरागरूपम् नो वाणुमात्रमपि तेहि सरागरूपं नो वाणुमात्रमपि तेः सकामरूपं ज्ञानामृतं समरसं गगनोपमोहम् ध्याता न ते हि हृदये न च ते समाधिर्ध्यानं न ते हृदये न बहिः प्रदेशः ध्यायं न ते हि हृदये न हि वस्तुकालो ज्ञानामृतं ना समरसं गगनोऽपमोहम् यत्सारभूतमखिलं कथितं मया ते त्वं न मेन महतो न गुरुर्न शिष्यः स्वच्छन्दरूपसहजम् ज्ञानामृतं समरसं गगनोपमोहम् कथमिह परमार्थं तत्त्वमानन्दरूपम् कथमिह परमार्तं नैव मानन्दरूपम् कथमिह परमार्थं ज्ञानविज्ञानरूपं यदि परमहमेकम् वर्तते व्योमरूपम् दहनपवनहीनं विद्धि विज्ञानमेकम् अवनिजलविहीनं विद्धिविज्ञानरूपं समगमनविहीनं विद्धिविज्ञानमेकं गगनमिव विशालं विद्धि विज्ञानमेकम् न शून्यरूपं न विशून्यरूपम् न शुद्धरूपं न विशुद्धरूपं रूपं विरूपं न भवामि किञ्चित् स्वरूपरूपं परमार्थतत्त्वम् मुञ्च हि संसारं त्यागं मुञ्च हि सर्वता त्यागात्यागविषं शुद्धममृतम् सहजं ध्रुवम् त्यागविषं सहजं ध्रुवम् नमस्ते शारदे देवि काश्मीरपुरवासिनि त्वामहम् प्रार्थये नित्यं विद्यादानञ्च देहि मे नमस्कारः